अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जाश्रवणकुतुक भाजौ चेरदुश्चारुवेगात् मृदु मृदु विहसन्तौ उन्मिषदन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्त व्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ मलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विददाते कौतुकं वासुदेव धृतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरभङ्कैः सस्मितं वन्द्यमानो द्रुतमतजननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राक्युवां चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदा तन्यदा धन्यधन्या कपटपशुपमध्ये मुक्तहासाङ्कुरं ते दशनमुकुलस्कृत्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी दारगैः साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनसुखविडालान् वत्सकाञ्चानुधावन् कथमपि हृतघासैः गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवतिलोकैः अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वं मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमधिक्यं देवसन्ध्यज्ञयाज्ञा दधिकृतमहरस्त्वं चारुणा चोरनेन तव दधिहृतमोषे घोषयोषा जनानाम् अपजदहृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यदास्त्वं समम शमय रोगान् वातगेहाधिनाथ शाकाक्रेतविधुं विलोक्य बलमित्यम्बां च तातं मुहुः सम्प्रात्यात तदा तदीयवचसा प्रोक्षिप्तबाहौ त्वयि चित्रं देवशशी सते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिता किल वपुः प्रागा विराट् रूपताम् किं वदेतमिति सम्भ्रमभाजमेनं ब्रह्मार्णवे क्षणममुं परिमज्यतातं मायां पुनस्तनयमोहमयीं वितन्वन् आनन्दचिन्मय जगन्मय पाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।